प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुः कामार्थसिद्धये प्रथमं वक्रतुं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजपत्रं चतुर्धकं लम्बोदरं पञ्चमञ्चाषष्टम् అష్టమో వికటమే చప్తమం విఘ్నరాజంచ ధూమ్రవర్మం తలష్టమం నవమం ఫాంద్రం దశమం వినాయకం ఏకాదశం గణపతి ద్వాదశం గజానం ద్వాదశైనా పఠేమరా न च विज्ञभयं तस्या सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभ्यते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद्गणपतिस्तोत्रं षष्टिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अचिञ्चाव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारामुत्तये ब्रह्मणे नमः यथङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं भवसिन्धुश्च तं गुरुं प्रणमाम्यहं सर्वतीवगाहस्य सम्प्राप्नोति फलं नरः गुरोः पादोदकं पीत्वा शेषं शिरसि धारयन् अज्ञानमूलहरणं जन्मकर्मनिवारकं ज्ञानवैराग्यसित्यर्थं गुरोः पादोदकं पिबेत् काशीक्षेत्रं निवासश्च जह्नवीचरणोदकं गुरुर्विश्वेश्वरसाक्षात् तारकं ब्रह्मनिश्चयः गुकारः प्रथमो वर्णः मायादिगुणभाचकः ऋकारोऽस्ति परं ब्रह्मा मायाभ्रान्तिविमोचकं कर्मणा मनसा वाचा सर्वदा राधयेद्गुरुं दीर्घदण्डं नमस्कृत्य निर्लज्जो गुरुसन्निधौ शरीरमिन्द्रियं प्राणमर्थस्वजनबान्धवान् आत्मदाराधिकं सर्वं सद्गुरुभ्यो निवेदयेत् गुरुरेको जगत्सर्वं सर्वं ब्रह्मविष्णुशिवात्मकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेद्गुरुं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वर गुरुसाक्षात् परं ब्रह्मा तस्मै श्रीगुरवे नमः श्री साईनाथ महाराज की जय भरद्वाज महाराज की जय गुरुदेव दत्त की जय श्री गुरुदेवदत्तक्रीगुरच शरण शरण दत्तगुरचरण शरण शरण साई चरण शरण शरण शरण